तत्र रेकार्डिंग दृश्यते वा हाँ स्क्रीन मध्ये? अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। वाक्यपदीयस्य अष्टषष्टि पर्यन्तं कारिकाः समाप्ताः। इदानीं नवषष्टितमा कारिका। एषा कारिका अस्माभिः इदानीं पृष्टव्या। पूर्वतनकारिकायां स्वरूपमिति कश्चित् व्यक्तिः स्वप्नोपदिश्यते, व्यक्ते कार्याणि संसृष्टा जातिस्तु प्रतिपद्यते इति प्रतिपादितम्। तत्र स्वप्न व्यक्ति अस्ति, स्वप्नी जाति अस्ति, व्यक्ति संसृष्टा जातिः प्रतिपद्यते इति अस्माकं विषयः आसीत्। कश्चित् तु स्वरूपमिति व्यक्तिः स्वप्न इति रीत्या उपदिश्यते इति उच्यते। व्यक्तेः कार्याणि व्यक्तिः संसृष्टा जाति निष्ठम् इति प्रतिपद्यते। एतद् अन्तिमकारिकायाः विवरणम् आसीत्। तदनन्तरं विषयः अनुवर्तते। वर्गस्य आरम्भे एकां सूचनां ददामि। अत्र महती वृष्टिः चलति। यदा कदाचित् विद्युत् गन्तुमर्हति, विद्युत् गच्छति चेत् पुनः तत्र वर्गः स्थगितः भवति। एका सूचना अस्ति। तदनन्तरम् इदानीं तस्य विपरीतम्, अर्थात् स्वप्न्या जाति अस्ति, स्वप्नी व्यक्ति अस्ति इति पक्षः अपि अत्र अस्ति। पक्षद्वयम् अस्ति। प्रथमपक्षे स्वप्न्या व्यक्ति इति आसीत्, स्वप्नी जाति इति आसीत्। इदानीम् अग्रिमकारिकायां शब्दव्यक्ति स्वप्नी इति तत्र स्वरूपम् इति सूत्रे, स्वरूपं शब्दस्य अशब्दसंज्ञा इति सूत्रे स्वरूपम् इति शब्दस्य स्वरूपं शब्दस्य अशब्दसंज्ञा इति तत्र स्वरूपं बोधकम् इति अध्याहार्य स्वरूपं बोधकम् इति अध्याहार्य शब्दस्य अग्निशब्दरूपं रूप व्यक्ति स्वरूपम् अग्निशब्दत्वं बोधकं संज्ञा इति अर्थः। कथमस्ति एकवारम् इतोपि वदामि। शब्दस्य स्वरूपं, शब्दस्य इत्युक्ते अग्निशब्दरूप व्यक्ति, स्वरूपम् अग्निशब्दत्वं, शब्दः नाम अग्नि, शब्दस्य नाम अग्निशब्दरूप व्यक्तेः स्वरूपं, स्वरूपमिति अग्निशब्दत्वं बोधकं संज्ञा इति अग्निशब्दत्वं संज्ञा अर्थात् जाति। तदनन्तरं पुनः किमस्ति?
इत्युक्ते तेन किं भवति एवम् अग्निशब्दत्वरूप जातिसंज्ञा व्यक्तिसंज्ञी इति भिन्नम् अर्थात् पूर्वोक्तप्रकारस्य किञ्चित् विपरीतं पक्षद्वयमस्ति अत्र पक्षद्वयम् अत्र द्वितीयं पक्षम् अत्र उपस्थापयति अनेन सामान्यरूपेण वयं कथयामः चेत् किमस्ति प्रथमपक्षे जाति संज्ञा व्यक्ति जाति संज्ञी द्वितीयपक्षे जाति संज्ञी व्यक्ति क्षम्यतां जाति संज्ञा व्यक्ति संज्ञी इति द्वितीयः पक्षः तदेव इदानीम् अग्रिमकारिकायाम् एतदुच्यते कारिकां पठामि कारिकां पठित्वा वयम् अग्रे तस्य विवरणं पश्यामः तत्र पठामः सप्निनीं व्यक्तिमिच्छन्ति सूत्रग्राह्यमथा परे सूत्रग्राह्यामथा परे इति अस्ति सूत्रग्राह्यामथा परे जाति प्रत्यायिता व्यक्तिः प्रदेशेषु उपतिष्ठते पुनरेकवारं सप्निनीं व्यक्तिमिच्छन्ति सूत्रग्राह्यामथा परे जाति प्रत्यायिता व्यक्तिः प्रदेशेषु उपतिष्ठते इदानीम् अत्र पदच्छेदं पश्यामः सप्निनीं व्यक्तिम् इच्छन्ति सूत्रग्राह्याम् अथ अपरे जाति प्रत्यायिता व्यक्तिः प्रदेशेषु उपतिष्ठते इति पदच्छेदः सप्निनीं व्यक्तिम् इच्छन्ति सूत्रग्राह्याम् अथ अपरे जाति प्रत्यायिता व्यक्तिः प्रदेशेषु उपतिष्ठते इति पदच्छेदः तत्र पूर्वं कैश्चित्तु इति आसीत् इतः पूर्वतनकारिकायाम् एकः पक्षः अस्ति अस्यां कारिकायाम् अथ अपरे इति विवरणस्य आरम्भः अथ अपरे अन्ये केचन आचार्याः इति तस्य अर्थः अथ अपरे इति कारणं द्वितीयः पक्षः कारणं पूर्वपक्षः तु पूर्वं यदुक्तं तत् कैश्चित्तु इति आरम्भः जातः केचन आचार्याः अत्र अन्ये अपरे आचार्याः सूत्रग्राह्याम् इति सूत्रेण बोधिताम् इति अर्थः सूत्रग्राह्याम् इति सूत्रेण बोधिताम् यदा अग्निर्ढक् इत्यादि सूत्रैः बोधिताम् इति अर्थः सूत्रग्राह्याम् यदा उदाहरणं वयम् अग्निर्ढक् इति सूत्रमेव स्वीकृत्य चर्चां कुर्मः तर्हि अग्निर्ढक् इति सूत्रेण बोधिताम् गृहीताम् इति सूत्रग्राह्याम् व्यक्तिम् अर्थात् अग्निशब्दरूपां व्यक्तिम् इति अर्थः
अग्निशब्दरूपां व्यक्तिम् इत्यर्थः। व्यक्तिं सप्निनीम् इच्छन्ति, सप्निनीम् इच्छन्ति, सप्नीरूपेण पश्यन्ति इत्यर्थः। अथ अपरे आचार्याः सूत्रग्राह्यां व्यक्तिं सप्निनीम् इच्छन्ति। सूत्रे यद् व्यक्ति अस्ति, अग्निशब्दः इति व्यक्ति अस्ति, तद् सप्नी इति अन्ये आचार्याः इच्छन्ति। पूर्वतनपक्षे तु व्यक्ति इति संज्ञा इति इच्छन्ति स्म। इतः पूर्वतनकारिकायाः पक्षः भिन्नः। तस्मिन् पक्षे व्यक्ति, सूत्रे उच्चारित व्यक्ति संज्ञा इति आसीत्। अस्मिन् पक्षे सूत्रे उच्चारित व्यक्ति सप्नीरूपेण इच्छन्ति इत्यर्थः। सप्नीरूपेण इच्छन्ति। सूत्रग्राह्यां सूत्रग्राह्यां व्यक्तिं सप्निनीम् इच्छन्ति अपरे आचार्याः। तस्मिन् विषये तत्र विवरणमस्ति। एवं वदन्ति, तत्र विवरणं, तत्र बोधकम् इति शब्दस्य एकः अध्याहारः क्रियते। तत्र स्वं रूपम् इति सूत्रमस्ति। स्वं रूपं शब्दस्य अशब्दसंज्ञा इति तत्र सूत्रे तत्र किं कुर्वन्ति एते, तत्र एक बोधक इति तत्र पश्यतु, तदा शब्दस्य अग्निशब्दादिव्यक्तेः स्वं रूपम् अग्निशब्दत्वादिबोधकम् इति अग्निशब्दत्वादिजातिः संज्ञा अग्निशब्दत्वादिव्यक्तिः सप्निनी इति पक्षः। एतस्य कारिकायाः मूल आशयः अत्र दत्तः अस्ति। पश्यतु, अग्निशब्दत्वादिकं बोधकम् इत्यर्थः, तत्र बोधम् इत्यर्थः इति अग्निशब्दत्वादिजातिः संज्ञा अग्निशब्दादि व्यक्तिश्च सप्निनी इति। तदेव वस्तुतः एतस्य कारिकायाः आशयः। अथ अपरे सूत्रग्राह्यां सूत्रबोध्यां व्यक्तिम् अग्निशब्दादिरूपां सप्निनीम् इच्छन्ति, जातिं च संज्ञाम् इति भावः। तदध्याहार्यम्। तत्र कथमस्ति, यदि सूत्रग्राह्यां व्यक्तिं सप्निनीम् इच्छन्ति, सूत्रे उक्त व्यक्ति सप्नी अस्ति चेत् स्वाभाविकरूपेण अपरः अर्थः तु प्राप्नोति एव। किं प्राप्नोति? यदि व्यक्ति सप्नी अस्ति चेत् जाति संज्ञा अस्ति, जातिं च संज्ञामिति इति भावः। जातिं च संज्ञामिति भावः। तत् वक्तव्यं नास्ति। एकं सप्नी इति वदति चेत् अपरं तु संज्ञा इति अर्थः तु प्राप्नोति एव। तत्र विशेषतया वक्तव्यं नास्ति, कारण सूत्रे उक्त व्यक्ति सप्नी अस्ति। तर्हि संज्ञा किं भवति? जाति भवति संज्ञा। तर्हि कथम् अत्र शाब्दबोधः भवति इति प्रश्नः। शाब्दबोधविषये प्रतिपादयति, जातिप्रत्यायिता व्यक्तिः प्रदेशेषु उपतिष्ठते इति। इदानीं संज्ञा अस्ति जाति, संज्ञा जाति अस्ति, सप्नी व्यक्ति अस्ति। तर्हि कथं प्रक्रिया भवति इति चेत् तदा जातिः संज्ञा भवति इति उक्तं। तर्हि प्रदेशेषु किं भवति? अग्नेर्ढक् इत्यादि प्रदेशेषु, अग्नेर्ढक् इत्यादि उदाहरणप्रदेशेषु यत्र लक्षणं भवति तत्र लक्षणेषु प्रदेशेषु इत्युक्ते अग्नेर्ढक् इत्यादि उदाहरणप्रदेशेषु इत्यर्थः। उदाहरणस्थानेषु इत्यर्थः। प्रदेशेषु इति उदाहरणस्थानेषु इत्यर्थः। प्रदेशेषु जातिप्रत्यायिता व्यक्तिः, जात्या बोधिता अथवा आक्षिप्ता व्यक्तिः। पश्यतु, जाति भवति संज्ञा,
जातिद्वारा व्यक्तिराक्षिप्यते। जाति तु यदा उदाहरणं जाति अस्ति, घटत्वं घटत्वम् आनयति, घटमानयति, घटत्वं तु आनयितुं न शक्नोति। तर्हि घटत्वद्वारा यदा घटम् इति घटत्वस्य बोधः एव प्रथमं भवति, बोधः भवति, परन्तु घटत्वं तु आनयितुं न शक्नोति। तेन कारणेन स जातिः, जातिद्वारा आक्षिप्तः व्यक्तिः तत्र भवति। अर्थात् जात्या बोधिता आक्षिप्ता व्यक्तिः प्रदेशेषु अग्निर्ढक् इत्यादिषु उपतिष्ठते इत्यर्थः। तत्र एवमस्ति, पश्यतु, जातिप्रत्यायिता, जातिप्रत्यायिता व्यक्ति, जात्या बोधिता व्यक्ति इत्यर्थः, अथवा जात्या आक्षिप्ता व्यक्तिः। एतद् वयं पूर्वमपि दृष्टवन्तः। कथं? यदा वयं पूर्वं चिन्तितवन्तः, घटमानय इति वयं वदामः। घटमानय इति वदति चेत्, यदा गामानय इति वयं वदामः, तर्हि गाम् इति श्रुत्वा अस्माकं मनसि गोत्वं, शासनालाङ्गूलककुतघुरविषाणिनां सम्प्रत्ययो जायते इति महाभाष्यं। तर्हि तस्य बोधः जायते, गोत्वं। तर्हि एतत् सर्वं मिलित्वा यद् रूपमस्ति तत्, परन्तु तद् रूपं तु आनेतुं न शक्नोति। तर्हि तद् जात्या किं भवति? व्यक्तिः आक्षिप्यते, व्यक्तिः आक्षिप्यते। तेन कारणेन व्यक्तिम् आनयति, गाम् आनयति, गोपदार्थम् आनयति। गोत्वं तु आनयितुं न शक्नोति, गोत्वं तु अमूर्तमस्ति, गोत्वम् आनयितुं कष्टं, न शक्यते। तर्हि गोत्वेन किं भवति? गो आक्षिप्यते। एवमेवम् अत्रापि किं भवति? जातेः, जात्या बोधिता आक्षिप्ता व्यक्तिः प्रदेशेषु, प्रदेशेषु इत्युक्ते अग्निर्ढक् इत्यादिषु प्रदेशेषु, उदाहरणप्रदेशेषु उपतिष्ठते। उपतिष्ठते इत्युक्ते ढगादि प्रत्ययान् स्वीकरोति इति अर्थः। ढगादि प्रत्ययान् इत्यादिषु उपतिष्ठते इति। तत्र एवमस्ति, भेदः किमपि नास्ति, उभयमपि समानम्। अर्थात् सर्व अग्निशब्देषु वर्तमानः अग्नित्वं, तत्र उभयत्रापि कोऽपि भेदः नास्ति। व्यक्तिसंज्ञा अथवा जातिसंज्ञा, व्यक्तिसंज्ञी अथवा जातिसंज्ञी इति वस्तुतः कोऽपि भेदः नास्ति, कोऽपि भेदः नास्ति, समानमेव अस्ति। अर्थबोधः अथवा शब्दबोधः तु समानः एव, कोऽपि भेदः नास्ति। तेन कारणेन व्यक्तिसंज्ञा तथा नास्ति, जाति अस्ति संज्ञा इति पक्षद्वयम् स्थापयति चेत् महान् भेदः अस्ति इति किमपि नास्ति, भेदः तु नास्ति। परन्तु कथं तर्हि पुनः किमर्थम् एवं भेदद्वयं, किमर्थम् एवं भेदद्वयम् अत्र प्रतिपादितम् इति चेत्, बोधप्रक्रियायां यद् परिवर्तनं भवति तद् सूचयितुं केवलम् अत्र एवमस्ति। बोधप्रक्रियाविषयः, अन्यत् किमपि नास्ति। तत्र बोधप्रक्रिया मध्ये भेदः अस्ति, बोधे भेदः नास्ति। बोधे तु कोऽपि भेदः नास्ति, बुद्धौ कोऽपि भेदः नास्ति, केवलं बोधप्रक्रियायां भेदः अस्ति। यदा संज्ञा संज्ञी इति वयं वदामः, जाति व्यक्ति इति वयं वदामः, तत्र जातिपदार्थः अथवा व्यक्तिपदार्थः एतदभिप्रायम् अनुसृत्य किं भवति? बोधौ भेदः भवति। यदा उदाहरणं जातिपदार्थः इत्युक्ते संज्ञी इति वयं चिन्तयामः चेत् जातेः प्राधान्यं भवति। व्यक्तिपदार्थः इति संज्ञी इति वयं चिन्तयामः, तर्हि पश्यतु, जातिपदार्थः अथवा संज्ञी इति चिन्तयामः चेत् जाति प्रधानः भवति, व्यक्तिगौणः भवति, अप्रधानः भवति। व्यक्तिपदार्थः संज्ञी इति वयं चिन्तयामः, तर्हि व्यक्ति प्रधानः भवति, जाति गौणः अथवा अप्रधानः भवति। इति वस्तुतः बोधप्रक्रियायां जात्याश्रित व्यक्ति इति भवति। तत्र
जाति यदि पदार्थः इति बोधप्रक्रिया भवति चेत् व्यक्तेः ज्ञानं जात्याश्रितेन भवति इत्यर्थः। जात्याश्रितेन व्यक्तिद्वारा भवति। व्यक्तिपदार्थम् इति वयं चिन्तयामः चेत् जातेः ज्ञानं व्यक्तौ आरोप्य तत्र स्वीकारः भवति। उभयमपि समानं। यदा वयं पश्यामः व्यक्तिपदार्थम् इति चिन्तयामः, अथवा व्यक्तिसप्नी इति चिन्तयामः चेत् यदा सप्निनीं व्यक्तिमिच्छन्ति इति पक्षं स्वीकुर्मः चेत् कथं भवति? जाति तस्य ज्ञानं तद् व्यक्तौ आरोप्य तदनन्तरं ततः कार्यं भवति इत्यर्थः। तदा जातिप्रत्यायिता व्यक्तिः इति वयम् उक्तवन्तः। पूर्वतन उदाहरणे जातिपदार्थम् इति वयं चिन्तयामः, जातिसप्नी इति चिन्तयामः चेत् व्यक्तेः ज्ञानं जात्याश्रितव्यक्तिरूपेण भवति इति उभयत्रापि अर्थबोधः तु भवत्येव, तत्र भेदः नास्ति। केवलं बोधप्रक्रियायाम् ईषन्मात्र भेदः अस्ति। परन्तु पक्षद्वयम् अस्मिन् विषये अस्ति तात्विकरीत्या इति दर्शयितुम् आचार्यः अत्र एतत् पक्षद्वयमपि आचार्यः अत्र प्रतिपादितवान् इति तावदेव एतस्मिन् विषये उक्तम्। तर्हि एकवारं पुनः अन्वयं पश्यामः। अथ अपरे सूत्रग्राह्यां व्यक्तिं सप्निनीम् इच्छन्ति तदा जातिः सप्न्या भवति। तद् अध्याहार्यं, तद् नास्ति तत्र। तदा जातिः सप्न्या भवति। व्यक्तिं सप्निनीम् इच्छन्ति तर्हि तत्र इतोपि एकः शब्दः एकं वाक्यं योजनीयं। किं? तदा जातिः सप्न्या। व्यक्ति सप्नी अस्ति चेत् जाति सप्न्या। पुनः द्वितीयपङ्क्ति। प्रदेशेषु यदा अग्नेर्ठक् इत्यादि उदाहरणप्रदेशेषु जातिप्रत्यायिता व्यक्तिः। जातिप्रत्यायिता व्यक्तिः इत्युक्ते जात्या बोधिता अथवा आक्षिप्ता व्यक्तिः प्रदेशेषु अग्निर्ढक् इत्यादि उपदेशप्रदेशेषु उपतिष्ठते, कार्यार्थम् उपतिष्ठते इति करणीयम्। कार्यार्थम् उपतिष्ठते। कार्यार्थम् इति तत्र शब्दः नास्ति, सः शब्दः तत्र योजनीयः। कार्यार्थम् उपतिष्ठते, ढगादि कार्यार्थम् इत्यर्थः। ढगादि कार्यार्थम्। अस्तु, तर्हि इदानीं वयम् एतं श्लोकं समापयामः। अहं पठामि। सप्निनीं व्यक्तिमिच्छन्ति सूत्रग्राह्यामथा परे जातिप्रत्यायिता व्यक्तिः प्रदेशेषु उपतिष्ठते। इदानीं वयम् इदानीं 69 कारिका समाप्ता। तर्हि अस्माकम् एक कश्चन विषयः इदानीम् अत्र समाप्तः। कः विषयः आसीत्? 58 तः 69 पर्यन्तं संरूपम् इत्यस्य विवरणम् आसीत्। संरूपं शब्दस्य अशब्दसंज्ञा इति सूत्रविवरणम् आसीत्। तत्र जाति व्यक्ति भेदकल्पना इति आसीत्। तदिदानीम् अत्र समाप्तम्। इतः परं कारिकात्रयं 70, 170, 270 इति कारिकात्रयं मीमांसकानां मते शब्दस्य एकत्वम् इति विषयः। शब्दस्य एकत्ववादिनः अपि सन्ति, नानात्ववादिनः अपि सन्ति। मीमांसकानां दृष्ट्या शब्दस्य एकतायाः वर्णनं, व्यक्तिसंज्ञापक्षः व्यक्तिसप्नीपक्षः इति एवं विषयाः अत्र चर्चिताः भवन्ति।
कुतः आरभ्य सप्ततितः आरभ्य द्विसप्ततिपर्यन्तं कारिकात्रयं सामान्यतः मीमांसकानां मतम् उपस्थापयति अत्र। तत्र शब्दः एकः अस्ति, शब्दः अनेकः अस्ति इति पक्षद्वयम्। तस्मिन् विषये इदानीं चर्चा। अग्रिमं कारिकां पठामः, विवरणमनन्तरं करिष्यामि। कार्यत्वे नित्यतायां वा कार्यत्वे नित्यतां वा केचिदेकत्ववादिनः केचिद् एकत्ववादिनः कार्यत्वे नित्यतायां वा कार्यत्वे नित्यतायां वा केचित् नानात्ववादिनः केचित् नानात्ववादिनः शब्दानाम् एकत्वम् अनेकत्वम् उभयमपि अत्र विव्रियते। पुनरेकवारं कार्यत्वे नित्यतायां वा कार्यत्वे नित्यतायां वा केचिदेकत्ववादिनः एकत्ववादिनः कार्यत्वे नित्यतायां वा कार्यत्वे नित्यतायां वा केचित् नानात्ववादिनः केचित् नानात्ववादिनः कार्यत्वे नित्यतायां वा केचित् एकत्ववादिनः कार्यत्वे नित्यतायां वा केचित् नानात्ववादिनः इति केचित् इति तत्र पक्षद्वयम्। शब्दस्य शब्दः कार्यः इति एकः पक्षः। शब्दस्य कार्यत्वे अर्थात् केषाञ्चन पण्डितानां केषाञ्चन दर्शनानाम् आचार्याणां मतं शब्दः कार्यः अस्ति। कार्यमित्युक्ते शब्दः उत्पन्नः भवति इति, तद् नित्यं नास्ति इत्यर्थः। कार्यमित्युक्ते नित्यं नास्ति, नित्यमस्ति चेत् कार्यं न भवति। तर्हि शब्दस्य कार्यत्वे शब्दः उत्पन्नः भवति इति पक्षे नित्यतायां वा अथवा तत्रैव केचन अपरः पक्षः शब्दः नित्यः इति, तस्मिन् पक्षे वा शब्दः कार्यः इति पक्षे वा अथवा शब्दः नित्यः इति पक्षे वा केचन आचार्यः शब्दस्य एकत्वं प्रतिपादयति। शब्दः एकः, तद् नित्यं वा भवतु कार्यं वा भवतु, परन्तु शब्दः एकः इति केषाञ्चन आचार्याणां मतम्। शब्दस्य कार्यत्वे नित्यतायां वा कार्यं वा भवतु नित्यं वा भवतु न भिन्नः विषयः, परन्तु तस्मिन् उभयतः अपि किं भवति, केचन एकत्ववादिनः सन्ति, शब्दः एकः इति। केचित् अन्ये केचन आचार्याः कार्यत्वे नित्यतायां वा एकं शब्दं कार्यं वा नित्यं वा भवतु, परन्तु शब्दः अनेकः शब्दनानात्ववादिनः, तेषां शब्दस्य नानात्वमस्ति इति पक्षद्वयमस्ति। तत्र मूलभेदः तु अस्ति एव। मूलभेदः शब्दः कार्यः अथवा शब्दः नित्यः इति दार्शनिकानां मध्ये महान् भेदः अस्ति, मतभेदः अस्ति। नैयायिकानां पक्षे तु शब्दः कार्यः भवति,
तस्य तेन शब्दः कार्यः भवति कारणं ते वदन्ति शब्दः उत्पद्यते कण्ठताल्वादिस्थानेषु अभिघातेन शब्दः वायोः अभिघातेन वायुः कण्ठताल्वादिस्थानेषु वायोः अभिघातः भवति एवम् अभिघातेन शब्दः उत्पद्यते एकनिमेषः वायोः कण्ठताल्वादिप्रदेशेषु अभिघातेन शब्दः उत्पद्यते यद् उत्पद्यते तत्सर्वम् अनित्यम् इति नैयायिकानां मतं तदाधारेण शब्दः अनित्यः इति शब्दः कार्यः इति तेषां मतं नैयायिकानां मतं पूर्वम् उच्चारणात् पूर्वं सः शब्दः नासीत् केवलं बोधविषयः आसीत् तदनन्तरं पुनः शब्दः उत्पन्नः जातः तेन कारणेन सः शब्दः किं भवति इति सः शब्दः कार्यः भवति इति तेषां पक्षम् अनित्यमस्ति किमर्थम् उत्पद्यते यद्यद् उत्पद्यते तत्सर्वं नश्यति तत्र संशयः नास्ति तेन कारणेन शब्दः कार्यः अनित्यः इति नैयायिकानां मतं मीमांसकानां तु किञ्चित् भिन्नमस्ति मीमांसकानां वर्णाः अर्थबोधकाः किमर्थम् इत्युक्ते तत्र केवलं वदति यदा अयं शब्दः कश्चन शब्दः ह्यः श्रुतः स एव शब्दः अद्यापि श्रुतः तर्हि तत्र ह्यस्तन यः शब्दः भवति स एव शब्दः इदानीमपि अद्यापि बोधविषयः भवति तर्हि सोऽयं शब्दः इति ह्यस्तनशब्दस्य स्मरणं भवति सोऽयं शब्दः इति तर्हि सः नित्यः अस्ति इति कृत्वा ह्यस्तनशब्दः अद्यापि उच्चारितः भवति यदि तद् नित्यं नास्ति चेत् तस्य उच्चारणं ह्यस्तनवर्णस्य अद्यवर्णः उच्चारणं न भवति इति तेषां मतं तर्हि वस्तुतः कथमस्ति ह्यः यः विषयः बोधविषयः शब्दः तदिदानीमपि बोधविषयः एव अस्ति स एव शब्दः इति सोऽयं शब्दः ह्यः श्रुतः यः ज्ञातः स एव शब्दः इदानीमपि तत्र बोधः अस्ति इति सप्रतिज्ञाहेतुः तेन कारणेन ते वदन्ति शब्दः नित्यः तेषां मते शब्दः नित्यः अस्ति वेदान्तिनां मतं तु किञ्चित् भिन्नमस्ति वेदान्तिनां मते ब्रह्म इति त्यक्त्वा परब्रह्म इति वयं वदामः ब्रह्म इति त्यक्त्वा अन्य सर्वम् अनित्यमस्ति ब्रह्मैव सत्यम् अन्य सर्वम् असत्यमस्ति अनित्यमस्ति ब्रह्म सत्यं तदेव नित्यम् अन्य सर्वं मिथ्या अस्ति तेषाम् अन्य सर्वम् अनित्यमस्ति यदि अनित्यमस्ति चेत् स्वाभाविकशब्दोऽपि अनित्यः तेषां पक्षे कारण तेषां दृष्ट्या शब्दः तु ब्रह्म नास्ति तेन कारणेन तेषां मते शब्दः अनित्यमस्ति
सांख्यानां मतं तु किञ्चित् इतोपि भिन्नमस्ति। सांख्यदर्शनिकानां मतं भिन्नम्। अहङ्कारात् उत्पन्नः शब्दतन्मात्राः भवन्ति इति तेषाम्। अहङ्कारात् उत्पन्नः किं भवति? शब्दतन्मात्राः। तद् विकृति इति वदति। तत् प्रकृति नास्ति, तद् विकृति इति उच्यते। तद् विकृति इति कृत्वा प्रकृति अस्ति सत्यं, विकृति इति अनित्यम् इति वदति। तर्हि नैयायिकानां मतं भिन्नम् अस्मिन् विषये, मीमांसकानां मतं भिन्नं, वेदान्तिनां मतं भिन्नमस्ति, सांख्यानां मतं भिन्नमस्ति, वैयाकरणानां किं मतम् इत्यपि द्रष्टव्यमस्ति अस्माभिः। वैयाकरणाः स्फोटवादिनः। तेषां सिद्धान्तानुसारम् उच्चारणेन कोऽपि शब्दः उत्पन्नः न भवति। उच्चारणेन कोऽपि शब्दः किं न भवति? उच्चारणेन कोऽपि शब्दः उत्पन्नः न भवति। किमर्थमिति तत्र वदति। तस्य कारणं किमस्ति? तस्य एतदस्ति, कारणं शब्दः नित्यः अस्ति। शब्दः नित्यः अस्ति, उच्चारणेन तस्य केवलम् अभिव्यक्ति भवति। शब्दः तु नित्यः एव अस्ति। केवलम् उच्चारणकाले शब्दः न उत्पद्यते, ध्वनिः उत्पद्यते। ध्वनिना शब्दः अभिव्यक्तः भवति इति पक्षः। तर्हि अभिव्यक्ति सिद्धान्तः अस्ति। तत्र अभिव्यञ्जनं भवति शब्दस्य, अन्यथा एवं नास्ति। किं नास्ति? शब्दः उत्पद्यते इति प्रयोगः नास्ति वैयाकरणानां। शब्दः तु नित्य एव इति वैयाकरणानां स्फोटवादिनाम् एतत् मतम्। उच्चारणेन एकः शब्दः न उत्पद्यते इति कृत्वा तस्य नाशः अपि न भवति। यस्य उत्पत्तिः भवति तस्य नाशः भवति। वैयाकरणानां सिद्धान्तानुसारम् उत्पत्तिरेव नास्ति, तर्हि तस्य नाशः अपि नास्ति, नित्यमस्ति। उच्चारणेन अभिव्यक्तः भवति शब्दः इति। शब्दनित्यत्ववादिनां पक्षे, शब्दनित्यत्ववादिनां मते शब्दः एकः इति विषये पक्षान्तरं नास्ति। नानात्वं तत्र शब्दनानात्वम् अर्थभेदानुसारम् आरोपितः अस्ति। भिन्नभिन्नशब्दाः इति दृश्यन्ते, श्रूयन्ते, ते शब्दाः केवलम् अर्थभेदानुसारम् आरोपितः भवति। शब्दः तु एकः एव, एकं नित्यम् इति शब्दनित्यवादिनां पक्षः। शब्दः कार्यम् इति ये वदन्ति, तेषां पक्षे अपि शब्दस्य एकत्वम् अस्ति। तत्र कथमस्ति? यदा अद्य घटः इति वयम् उक्तवन्तः, अद्य उक्तः वर्णः वा, अद्य उक्तं पदं वा, अद्य उक्तं वाक्यं वा भवतु, तद् पुनः यदा उच्चारणं भवति तदा प्रथमम् उच्चारितं भिन्नं, तदनन्तरम् उच्चारितं भिन्नं भवति। तत्सत्यं। तथापि तत्र रूपसामान्यम् अस्ति। ह्यः अपि घटः इति उच्चारितः सः भिन्नः, अद्यापि घटः इति उच्चारितः सः भिन्नः, परन्तु ह्यस्तन उच्चारित घटशब्दे अद्य उच्चारित घटशब्दे च किञ्चित् रूपसामान्यं तु अस्ति एव। भिन्नभिन्नकाले उच्चारितः सत्यं, भेदः अस्ति। प्रातःकाले घटः इति उच्चारितः, मध्याह्ने घटः इति उच्चारितः, भेदः अस्ति। प्रातःकाले उच्चारितः घटः, मध्याह्ने उच्चारितः घटः भिन्नः, परन्तु रूपसाम्यं तु अस्ति।
रूपसमानता अस्ति एव समानमेव रूपमस्ति प्रातःकालस्य अनन्तरं मध्याह्नस्य भिन्नभिन्नकाले उच्चरितघटशब्दस्य घटशब्दयोः रूपसमानता तु अस्ति एव धकारोत्तर अकारोत्तर टकारोत्तर अकारोत्तर विसर्गः इति रूपसमानता आनुपूर्वी समानमस्ति तेन कारणेन रूपसामान्याद् वा सिद्धम् इति अस्ति तत्र नियमः रूपसामान्याद् वा सिद्धम् इति रूपसामान्येन रूपसामान्याद् वा सिद्धम् इति तत्र स एवायं शब्दः पूर्वमुच्चारितः इदानीमपि श्रूयते स एवायं शब्दः रूपसामान्याद् वा इति तत्र कश्चन सिद्धान्तः तत्र तदाधारेण सः शब्दः एकः एव अस्ति रूपसामान्यात् एकत्वं तत्र उच्यते तदनन्तरं यथा तर्हि सः वदति ते वदन्ति यदि शब्दः एकः अस्ति चेत् एकशब्देन अपरशब्दस्य व्यवधानं तु न भवेत् कालेन वा अन्यशब्देन वा एकस्य शब्दस्य व्यवधानं तु भवितुं न अर्हति वर्णानां वर्णान्तरेण वा पदानां पदान्तरेण वा इति व्यवधानं परन्तु अस्ति एव कारणम् एकैकम् उच्चारणानन्तरमेव अपरस्य उच्चारणं भवति एकस्मिन् काले तु उच्चारणं न भवति व्यवधानं तु भवति एव एकपदं तदुच्चार्य तदनन्तरम् अपरस्य पदस्य उच्चारणं भवति साक्षात् तु न भवति एकदा तर्हि तत्र व्यवधानं तु भवत्येव अनन्तरं कालेनापि व्यवधानं भवति अद्य उच्चारितः शब्दः श्वः उच्चारितः शब्दः तत्र कालव्यवधानम् अस्ति द्वयोः मध्ये तर्हि यदि नित्यमस्ति चेत् कथं व्यवधानं भवितुमर्हति यदि नित्यमस्ति यद् तस्य नित्यमस्ति चेत् व्यवधानं भवितुं न अर्हति खलु कालव्यवधानम् अस्ति खलु तत्र इदानीं प्रातःकाले कश्चन शब्दः उच्चारितः घटः तदनन्तरं मध्याह्ने वयं घटः इति उच्चारणं कुर्मः तर्हि तत्र कालेन व्यवधानं जातं खलु कालेन कश्चन व्यवधानम् अभवत् यदि नित्यमस्ति तद् प्रातःकाले मध्याह्नपर्यन्तं तदेव तिष्ठति खलु तत्र व्यवधानं तु न भवति एक ब्रेक् अभवत् खलु प्रातः घटः इति उच्चारितः तदनन्तरं मध्याह्ने तन्मध्ये एक ब्रेक् अस्ति तदेकं व्यवधानमस्ति यदि नित्यमस्ति चेत् तदा व्यवधानं भवितुं न अर्हति नित्यमस्ति चेत् एवं व्यवधानं भवितुं न अर्हति एवं पदानां पदान्तरेण वर्णानां वर्णान्तरेण व्यवधानं तु भवत्येव तर्हि तत्र तद् केवलम् उपलब्धौ व्यवधानमस्ति यथा वयं शब्दानां प्राप्तौ व्यवधानं भवति तत्सर्वं तद् वस्तुतः ओरिजिनल् नास्ति तद् शब्दे तद् व्यवधानं नास्ति तद् केवलम् उपलब्धौ व्यवधानमस्ति यदा एक एव शब्दः एकस्मिन्नेव काले भिन्नभिन्नस्थानेषु उच्चार्यते चेदपि तस्य एकत्वं तु न नश्यति तस्य एकत्वम् अस्ति एव कथम् एवम् एकत्वं भवति इति चेत् यदा वयं पश्यामः सूर्यः एकः एव परन्तु सूर्यस्य सर्व भिन्नभिन्नस्थानेषु भिन्नभिन्नस्थानेभ्यः सूर्यं द्रष्टुं शक्नोति भिन्नभिन्नस्थानेभ्यः सूर्यं द्रष्टुं शक्नोति इति कृत्वा सूर्यस्य नानात्वम् अस्ति वा सूर्यस्य नानात्वं नास्ति अथवा भिन्नभिन्न उपाधिभेदानुसारं सूर्यः तत्र तत्र दृश्यते जलाशयेऽपि दृश्यते अन्यत्रापि दृश्यते तेन कारणेन उपाधिभेदेन सूर्यस्य नानात्वम् अस्ति वा नास्ति एक एव सूर्यः
उपाधिभेदेन भिन्नभिन्नस्थानेषु दृश्यते तावदेव अस्ति। तर्हि तस्य स एवायं शब्दः इति रूपसामान्याद् वा इति तत्र सिद्धमिति शब्दनित्यत्वपक्षः अस्ति। तत्र महाभाष्ये पक्षद्वयमपि प्रतिपादितमस्ति। एकः शब्दः बह्वर्थः पक्षाः पादाः माशाः इति भाष्यमन्ति। तत्र एकशब्दः बह्वर्थः इति अस्ति। अनन्तरं पुनः नानात्वपक्षः अपि तत्र प्रतिपादितः अस्ति। तत्र नानात्वपक्षे कथं प्रतिपादयति? तत्र महाभाष्ये तत्र अस्ति तद् यः सारण्यके ससमीपके सस्तण्डिलके वर्तते तस्य इदं ग्रहणम् इति महाभाष्यम्। तद् यः सारण्यके ससमीपके सस्तण्डिलके वर्तते तस्य इदं ग्रहणम्। शब्दः अनित्यः इति पक्षे शब्दनानात्वं सम्यक् अस्ति। कारण शब्दः अनित्यः चेत् तस्य नानात्वं भवत्येव। तर्हि शब्दानित्यत्वपक्षे तेषामपि मध्ये शब्दस्य एकत्वमपि अस्ति। अर्थात् शब्द अनित्यपक्षे शब्दकार्यपक्षे अपि किमस्ति? कार्यपक्षे अपि एकत्ववादः सन्ति तत्र नित्यतायां वा, अनन्तरं कार्यत्वे नित्यतायां वा केचित् नानात्ववादिनः इति अस्ति। नानात्ववादिनः अपि सन्ति। यदा एक एव गोशब्दः गौ इत्यर्थे, आकाश इत्यर्थे, सूर्यः इत्यर्थे इति भिन्नभिन्न अर्थेषु तस्य शब्दस्य प्रयोगः भवति। अर्थात् एक एव शब्दः अनेकेषु अर्थेषु प्रयुज्यते। एक एव शब्दः अनेकेषु अर्थेषु तस्य प्रयोगः भवति इति। एवमेव एतद् यदा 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 वयं पश्यामः ग्रामशब्दः अपि एवमेव अनेकार्थकः। ग्रामशब्दस्य प्रयोगः कुत्र कुत्र भवति इति तत्र उक्तं। कुत्र कुत्र भवति तदेव इदानीम् अहम् उक्तवान्। सारण्यके वनम् इत्यर्थे ग्रामशब्दस्य प्रयोगः भवति। पुनः तत्र द्वितीयं तु सस्तण्डिलके ससीमके अतिर्ति तत्र सीमा इत्यर्थे तस्मिन् प्रदेशे प्रयोगे तथा अस्ति। सस्तण्डिलके इति उषरप्रदेशः मरुप्रदेशः इव यत्र बीजाः न भवन्ति तत्र तादृशप्रदेशः इत्यर्थे ग्रामशब्दस्य प्रयोगः अस्ति। तर्हि ग्रामशब्दस्य एतेषु सर्वेषु अर्थेषु प्रयोगः अस्ति। अत्रापि शब्दः एकः परन्तु नानार्थेषु प्रयोगः। शब्दः एकः नानार्थेषु प्रयोगः भवति। तेन कारणेन एतस्मिन् विषये वस्तुतः वयं चतुर्था वर्गीकरणं कर्तुं शक्नुमः। एतस्मिन् विषये शब्दः नित्यम् एकः इति एकः पक्षः। शब्दः नित्यम् अनेकः इति द्वितीयः पक्षः। शब्दः कार्यम् एकः इति तृतीयः पक्षः। शब्दः कार्यः अनेक इति चतुर्थः पक्षः। किं किं भवति? नित्यम् एकं, नित्यम् अनेकं, कार्यम् एकं, कार्यम् अनेकम् इति चत्वारि मतानि सन्ति अस्मिन् विषये। नित्यम् एकं, नित्यम् अनेकं, कार्यम् एकं, कार्यम् अनेकम् इति। यदि चत्वारः विषयाः तदेव कार्यत्वे नित्यतायां वा केचित् एकत्ववादिनः। तत्र पश्यतु, कार्यं
तत्र नित्यम् एकं नित्यम् अनेकम् इति तत्र अभिप्रायः। कार्यत्वे नित्यतायां वा केचित् एकत्ववादिनः, कार्यत्वे नित्यतायां वा केचित् नानात्ववादिनः। अर्थात् कार्यम् एकं कार्यम् अनेकं, नित्यम् एकं नित्यम् अनेकम् इति चत्वारि मतानि अत्र सन्ति इत्यर्थः। एतस्मिन् विषये पुनः अग्रिमकारिकायां तत्र मीमांसकानां मतम् अग्रिमकारिकायां पुनः विव्रियते 1 इति। वयं तद् अग्रिमदिवसे पश्यामः। इदानीं वयम् एतदेकवारम् उक्त्वा वयम् अद्य कार्यत्वे नित्यतायां वा कार्यत्वे नित्यतायां वा केचिदेकत्ववादिनः केचित् एकत्ववादिनः एकत्ववादिनः कार्यत्वे नित्यतायां वा कार्यत्वे नित्यतायां वा केचित् नानात्ववादिनः केचित् नानात्ववादिनः